रुद्राय ॐ नमस्ते रुद्रमन्यवभूतोधैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तैषः शिवतमा शिवम् बभूवते धनुः शिवा शरव्या यातभतया न रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिजागसीः यामिषम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरिकृताम् कुरुमाहि पुंसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्याभिषक् अहीगुश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असंयस्ताम्र अरुण उत बभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दिक्षुः श्रिताः सहस्रशो वैशागुम् हेरयीमहे असंयाभसर्पतिनीलग्रीभो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमञ्चधन्वनस्त्वमुभयोरात्मयोर्जाम् याश्च देहस्त इषवः पराता भगवो भवा अवदत्य धनुष्वम् सहस्राक्षसिते शुधे निशील्य श्रीयानाम् मुखा शिवो नः सुमना भव विज्यम् धनः कपद्दिनो विशल्यो बाणवागुम् पुता अनेसन्धस्येषव आभुरस्य निषङ्गधिः या ते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मानुनिष्कतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तवधन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो यैषुधिस्तभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिवाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय त्रिषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्येत्यै जगताम् पतये नमो नमो रुद्राय तथाविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय सपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय क्रन्दयते भक्तीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे सेनानाम् पतये नमो नमो निषङ्गिण इषुधिवते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते सायूनाम् पतये नमो नमो निजेरवे परिचरायारण्यानाम् पतये नमो नमः श्रुकामिभ्यो जिघागुम् सद्भ्योमुष्णताम् पतये नमो नमो शिमध्वानक्तञ्जलभ्यः प्रकुन्दानाम् पतये नमो नम उष्णीषिणे गिरिजराय कुलुञ्चानाम् पतये नमो नमः